वार्षिकोत्सवे सर्वेषां हार्दं स्वागतं करोमि। कार्यक्रमस्य आरम्भे वयं ध्येयमन्त्रं वदामः। सर्वे सम्यक् उपविशन्तु, कशेरुः सरलं भवतु, हस्तौ योजयन्तु, नेत्रे निमीलयन्तु। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये, वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। शुभ सायं। शुभ सायं। इदानीम् अहम् अतिथिमहोदयां निवेदयामि यत् भारतमातुः पूजनेन तथा दीपप्रज्वलनेन कार्यक्रमस्य आरम्भं करोतु। अद्यतन कार्यक्रमस्य प्रमुखः अतिथिः अस्ति डॉक्टर पल्लवी टिप्निस् महोदया। डॉक्टर पल्लवी टिप्निस् होमियोपैथिक वैद्या अस्ति। BHMS बैचलर ऑफ होमियोपैथिक मेडिसिन एंड सर्जरी, CCH सर्टिफिकेट इन कम्युनिटी हेल्थ, CGO सर्टिफिकेट कोर्स इन गायनेकोलॉजी एंड ऑब्स्टेट्रिक्स एते उपाधयः सा प्राप्तवती अस्ति। सा 20 वर्षेभ्यः रोगिणां चिकित्सां कुर्वती अस्ति। इदानीं सा नवीन पनवेल मध्ये बालाजी सिम्फनी नाम्ना संकुले निवासी वसति। तत्र एव तस्याः चिकित्सालयः अपि अस्ति। सङ्गीतक्षेत्रे तथा नृत्यकलाक्षेत्रे अपि तस्याः रुचिः वर्तते। शास्त्रीयसङ्गीतपरीक्षायाः 4 परीक्षाः सा दत्तवती। एतादृशी बहुगुणी विदुषी अस्मभ्यम् अतिथिरूपेण प्राप्तम्। एतत् अस्माकं स्वागतम्। इदानीम् अहं बालकेन्द्रस्य सहशिक्षिकां शर्वरी भगिनीं प्रार्थयामि। कृपया अतिथेः स्वागतं करोतु। मंचे उपस्थिता अस्ति संस्कृतभारत्याः कुलाबा जनपदस्य बालकेन्द्रस्य प्रमुखा प्रतिमा जोगळेकर भगिनी। स्वागतम्। प्रतिमा भगिनी प्रार्थयामि संस्कृतभारत्याः प्रास्ताविकं ददातु। नमो नमः सर्वेभ्यः। सर्वेभ्यः
अस्ति अर्थात् न केवलं भारते विदेशे अपि संस्कृत भारती संस्थायाः शाखाः सन्ति। तर्हि गृहे गृहे संस्कृतम् इति संस्कृत भारती संस्थायाः घोषवाक्यमस्ति। संस्कृतस्य प्रचारः तथा संस्कृतस्य प्रसारः इति संस्कृत भारती संस्थायाः मुख्यः हेतुः वा उद्देश्यमस्ति। संस्कृत भारती संस्थायाः विविधाः आयामाः सन्ति। आयामाः म्हणजे विविध प्रकार आहेत, त्याच्या वेगवेगळे उपक्रमाः आयामाः। अहम् एकैकस्य विषये वदामि। प्रथममस्ति बालकेन्द्र। सर्वेषां बालकानां कृते अस्ति, ये लघुबालकाः सन्ति, यथा संस्कारवर्गः अस्ति तथा एव बालकेन्द्रमस्ति। सर्वे जानन्ति इदानीं सर्वे बालकाः तत्र बालकेन्द्रे आगच्छन्ति। तर्हि ते कथा, गीतं, स्तोत्रं, श्लोकम्, अनन्तरं क्रीडा अपि सर्वं संस्कृतमाध्यमेन एव। अत्र शिक्षिकाः संस्कृतेन एव पाठयन्ति, सूचनाः अपि संस्कृतमध्ये एव सन्ति, तथा बालकाः अपि सम्यक् अवगच्छन्ति अपि। तर्हि लघुबालकानां कृते अस्ति बालकेन्द्रम्। अनन्तरं यदि बालकाः ज्येष्ठाः भवन्ति, सप्तमी अष्टमी नवमी अथवा अन्ये, तर्हि तेषां कृते अस्ति देववाणी उपक्रमः। देववाणी अर्थात् अत्र बालकाः तु केवलं पठन्ति, तेषां कृते लेखनकार्यं नास्ति, परन्तु यदि देववाणी परीक्षा अस्ति तर्हि ते अत्र आगत्य शिक्षिका तु पाठयति, परन्तु ते पुस्तिकायां लिखन्ति अपि। तर्हि लेखनपरीक्षा अपि भविष्यति। ये ज्येष्ठाः बालाः सन्ति, बालकानां कृते अपि एकः सम्यक् उपक्रमः अस्ति, पत्राद्वारा संस्कृतं। म्हणजे तुम्ही शाळेत जेव्हा असताना तर संस्कृत कोणी शिकलेलं असेल, संस्कृत माहिती असेल, किंवा काहींना संस्कृत शिकायची आवड असेल पण शाळेत संस्कृत नाही, तो अपि कार्यं भवतु। परन्तु बालकानां कृते अपि सम्यक् उपक्रमः अस्ति, यत् पत्राच्या द्वारा संस्कृतं 11 भाषा आपल्याला संस्कृतमध्ये ट्रान्सलेशन करू शकतो, ते शिकण्यासारखं आहे। 6 महिन्यात एक, असं वर्षात 2 परीक्षा असतात। वर बसल्या आपण संस्कृत भाषा शिकू शकतो। यदि बालकाः अत्र बालकेन्द्रे आगच्छन्ति, गृहं वदन्ति चषकः, चमसः, कङ्कतं, कङ्कणं, संख्या अपि ते वदन्ति 1 2 3 10पर्यन्तं। सर्वे सम्यक्रीत्या संस्कृतं वदन्ति। तर्हि गृहं गत्वा ते पृच्छन्ति, आई ह्याला काय म्हणतात, त्याला काय संस्कृतमध्ये म्हणतात, त्याला काय म्हणतात सांग। तर्हि यदि बालकानां कृते अपि संस्कृतम् आवश्यकं, ते अपि वक्तुं शक्नुवन्ति। तर्हि सर्वे मम विनन्ति अस्ति, तथा आग्रहः अपि अस्ति, सर्वे बालकाः अवश्यम् एकस्य उपक्रमे सहभागं कुर्वन्तु। पत्राच्या द्वारा संस्कृतं पूर्णभगिनी गणितविषये तत् उपक्रमः अस्ति, रजिस्ट्रेशन कथं करणीयमस्ति, तुम्ही संस्कृत शिकायचं आणि तुमची जी भाषा आहे त्या भाषेत त्याची उत्तरं लिहून पाठवायची, विषय असतो उपक्रम। अनन्तरम् अस्ति गीतावर्गः। केचन बालकाः ज्येष्ठाः भगवद्गीतायाः श्लोकं पठितुम् इच्छन्ति, तथा तेषाम् अर्थः अपि ज्ञातुम् इच्छन्ति, तेषां कृते अस्ति गीतावर्गः। अनन्तरम् अस्ति सम्भाषणवर्गः। सम्भाषणवर्गः तु संस्कृतभाषायाः प्राणभूतः उपक्रमः अस्ति। 10 दिवसाचा तो वर्ग असतो। प्रतिदिनं घंटाद्वयम् असं 10 दिवस सलग संस्कृत भाषा शिकण्यासाठी यायचं। सगळ्यांसाठी उपक्रम आहे, तर वयाची अट नाही। 10 दिवसानंतर तुम्हाला छोटी छोटी वाक्य संस्कृतमध्ये बोलता येऊ शकतात। हे उपक्रमाचं वैशिष्ट्य। एषः संस्कृतभाषा मुख्य उपक्रम अस्ति। अनन्तरम् एकवारं यदि पत्राच्या द्वारा अभवत्, अनन्तरं सम्भाषणवर्गः अभवत्, तर्हि अनन्तरं किं, तर्हि अनन्तरं भाषाबोधनवर्गः अस्ति। किञ्चित् स्तरवर्धनम् आवश्यकं। यदि संस्कृतम् अहं वक्तुम् इच्छामि तर्हि किञ्चित् व्याकरणमपि आवश्यकं। विशेषशब्दाः ये सन्ति संस्कृतमध्ये तेषां ज्ञानमपि आवश्यकं। तर्हि तस्य कृते भाषास्तरवर्गः, भाषाबोधनवर्गः, अनन्तरम् अस्ति प्रबोधनवर्गः, अनन्तरं साक्षात्
आता दिसतात. बहवः कार्यक्रमाः सन्ति प्रत्येकस्य कार्यक्रमस्य आरम्भं वयं केन सुभाषितेन कुर्मः बालकाः एव तत्र आगत्य सुभाषितं वदन्ति तथा निवेदनमपि बालकाः एव कुर्वन्ति वंदित दिव्य रूप भुक्तिं च मुक्तिं च ददासि नित्यं भावानुसारेण सदा नराणाम्। करोतु कल्याणं आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोस्तुते। दीपमुद्रे स्थितो ब्रह्मा दीपमध्ये तदादद दीपाग्रे शङ्करप्रोक्तो सन्ध्यादीपं नमोस्तुते। रामं स्कन्दं हनुमन्तं वैनतेयं मृगोदरं शयने नित्यं दुःस्वप्नस्तस्य नश्यति। अगस्त्यमाधवश्चैव मुचकुन्दो महामुनिः कपिलो मुनिरास्तिकः पञ्चैते सुनशायिनः। नमो नमः।
हस्तस्य भूषणं नानं सत्यं कण्ठस्य भूषणं श्रोत्रस्य भूषणं शास्त्रं भूषणे किं प्रयोजनम् इदानीं वयं सङ्ख्यागीतं शृणोतु अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधिकम् इंदिरामन्दिरं चेतसा
नमो नमः मम नाम रुद्रप्रसाद विशालनाथवर नरस्यावरणं रूपं रूपस्यावरणं गुणः गुणस्यावरणं ज्ञानं ज्ञानस्यावरणं क्षमा किन्तु हास्य विनोद भवतु वा शृणुमः एका विनोदकणिका साधु इंस्टाग्रामे एव निवसति नमो नमः पुनः आरभ्य पाठे उद्दीन सिद्ध्यन्ति कालानि मनोरथे ननि सुप्तस्य शिवस्य रक्षन्ति मुखेन्द्रः इदानीं दिव्या आरुषि मन्त्रं पाठ तथा शार्दूल सादरीकुर्वन्ति नाम रामायणम् ब्रह्मार्य मर प्रार्थितराम
परम् प्रियवाक्यप्रदानेन सर्वे दुष्यन्ति यत्तवः तस्मात् तदेव वक्तव्यं वचने कादरिद्रताः। विमानं तु बहु सुन्दरमस्ति, किन्तु आकाशः एव पतति चेत् किं भवति पश्यामि। कलरफुल वाला तुम्ही असं बघितलं ना त्याला असं बेवड्याचं क्यूट वर्जन असतं ना वनमस्ति वने एकः शशकः निवसति एकदा शशकः वृक्षस्य अधः निद्रां करोति वृक्षात् एकं पर्णं पतति शशकः धावतु धावतु आकाशः पतति धावतु धावतु आकाशः पतति। तत्र एकः हरिणः आगच्छति हरिणः पृच्छति किमर्थं धावति धावतु धावतु आकाशः पतति। तत्र एकः कच्छपः आगच्छति कच्छपः पश्यति शशकः धावति हरिणः अपि वेगेन अनुधावति शशकः अपि मन्दं मन्दं चलति। तत्र एकः वानरः आगच्छति वानरः पश्यति शशकः धावति हरिणः अपि वेगेन अनुधावति कच्छपः अपि मन्दं मन्दं चलति वानरः अपि कूर्दति। तत्र एकः गजः आगच्छति गजः आगच्छति गजः पश्यति शशकः धावति हरिणः अपि वेगेन अनुधावति कच्छपः अपि मन्दं मन्दं चलति वानरः अपि कूर्दति। तत्र एकः व्याघ्रः आगच्छति किं भो किमर्थं धावति धावति अहम् अनुधावामि। किं भो किमर्थं धावति अहं न जानामि कच्छपः धावति अहम् अनुधावामि। कच्छपः किं भो किमर्थं धावति अहं न जानामि हरिणः धावति अहम् अनुधावामि। हरिणः किं भो किमर्थं धावति अहं न जानामि शशकः धावति अहम् अनुधावामि। शशकः किं भो किमर्थं धावति धावतु धावतु आकाशः पतति। आकाशः पतति वा कुत्र दर्शयतु। तत्र तत्र एतत्तु पर्णमस्ति आकाशः न। एतत्तु पर्णमस्ति आकाशः न। शशकः किमपि न वदति पलायति।
दीपः प पुस्तकं कूपी प पेटिका अरे कौन है अरे कंसः कौन है सूर्यः नदी अरे उत्तमम् उत्तमम् इदानीं समापयामः वा छान प्रोग्राम झाला. सगळ्या मुलांनी खूप सुंदर सादरीकरण केलं. त्याची स्टोरी होती सगळ्यांची खूप छान होती, डान्स छान होता, सगळं खूपच छान केलं. कोणालाच कमी नंबर 1 किंवा नंबर 2 देऊ शकता, सगळे तुम्ही नंबर 1 आहात. तुमच्या सगळ्यांसाठी अशीच प्रगती करत जा. सगळ्यांना ऑल दी बेस्ट. खूप छान शिका, खूप मोठे. धन्यवाद भगिनी. थोडं निर्देशन कार्य सर्वही भगिनी प्रार्थयामि. नमः सर्वेभ्यः. टिप्पणीस् महोदया स्वस्य व्यथा दिनचर्या अतः अगत्य अस्माकं बोधनं कृतवती, प्रोत्साहनं च दत्तवती. अतः अहं धन्यवादः करोमि. तस्याः भाषणेन न तु केवलं छात्राः किन्तु वयमपि प्रेरिताः. इदानीं वयम् अधिक उत्साहेन संस्कृतस्य अभ्यासं तथा प्रचारं प्रसारं च कुर्मः. अन्ते अहं सर्वान् पालकान् धन्यवादं व्यवहरामि यत् ते प्रतिवर्गे छात्रान् उत्साहेन आनीतवन्तः. परीक्षा अपि आसीत् तर्हि कदापि अवकाशं न स्वीकुर्वन्तः. बहवः धन्यवादः. शान्तिमन्त्रेण कार्यक्रमं समापयामः. सर्वे सम्यक् उपविशन्तु, शरीरं सरलं भवतु, हस्तौ योजयन्तु, नेत्रे निमीलयन्तु.